ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಸಿ ಎಸ್ ಟಿ ಚಾನಲ್ ಇವತ್ತು ನಮ್ಮ ಮನೆಯ ಫ್ರೈಡೇ ಪೂಜೆ ಶುಕ್ರವಾರ ನಾವು ಲಕ್ಷ್ಮೀ ಪೂಜೆ ಮಾಡಿ ಲಕ್ಷ್ಮಿ ಅಷ್ಟೋತ್ತರ ಆಗಿರ್ಬೋದು ಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ಅಷ್ಟಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ಯಾವುದಾದ್ರೂ ಸರಿ ಒಂದು ಸ್ತೋತ್ರಗಳನ್ನು ಒಂದು ಮೂರು ಸ್ತೋತ್ರಗಳನ್ನಾದರೂ ಸಹ ನಾವು ಪಠಣೆ ಮಾಡಬೇಕು ಮನೆಯಲ್ಲಿ ಶಾಂತಿ ನೆಲೆಸುತ್ತೆ ಮತ್ತು ಮನಸ್ಸಿಗೂ ಸಹ ನೆಮ್ಮದಿ ಸಿಗುತ್ತೆ ಬೆಳಗ್ಗೆ ಮಹಾಲಕ್ಷ್ಮಿನ ಪೂಜೆ ಮಾಡಿ ಅಷ್ಟಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರ ಹೇಳೋದ್ರಿಂದ ಮನೆಗೆ ತುಂಬ ಒಳ್ಳೆಯದಾಗುತ್ತೆ ಮತ್ತು ನೆಮ್ಮದಿನೂ ಸಹ ಸಿಗುತ್ತೆ ಬನ್ನಿ ಫಸ್ಟ್ ಟೈಮ್ ನಮ್ಮ ವಿಡಿಯೋ ನೋಡ್ತಾ ಇದ್ರೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡ್ಕೊಳ್ಳಿ ಫ್ರೆಂಡ್ಸ್ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಕಮೆಂಟ್ ಮಾಡಿ ಸರ್ವ ಮಂಗಳ ಮಾಂಗಲ್ಯ ಶಿವೇ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣ್ಣತ್ರ ಗೌರಿ ನಾರಾಯಣಿ ನಮಸ್ತೇ ಶ್ರೀ ಅಷ್ಟಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರಂ सुमनसवन्दितसुन्दरि माधवी चन्द्रसहोदरी ममयी मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलवाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवार्षिणि शान्तियुते जय जय हि कादुसूदनकामिनि आदिलक्ष्मिसतपालय माम् आयिकली कल्मशनाशिनि कामिनि वैदिकरूपिणि वेदमयी क्षीरसमत्मवा मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुचवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदपालय मां जय वरवर्षिणि वैष्णविभार्गवि मन्त्रस्वरूपिणि शीघ्रफलप्रद सुरगुणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचिनि साधु जनाश्रितपादयति जय जय हे मधुसूदनकामिनि दह्यलक्ष्मि सदपालय मां जय जय दर्कति नाशिनि कामिनि सर्वफलप्रतशास्त्रमयी रथगचतुरगपदादिसमारुत परिजनमण्डितलोकनुति सुपूजित ता सेवित तापनिवारिणि ता पातयति जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय सकलसुरासुरदेवमुनीश्वर मानसवन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सदपालय मा जय कमलवासिनि सद्गतिदायिनि ज्ञानि चितकुङ्कुमधुसरभूषित वाशित् वाद्यनुदे कनकधरास्तुति वैभववन्दि शङ्कर दीशिकमान्यपदे जय जयी विजय विजयलक्ष्मि सदपालय शान्ति हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितबलप्रदहस्तयुति जय जय हि मधुसूदनकामिनि विद्यालक्ष्मि सदपालय निनाथसुवाद्यनुते विदपुराणिदः ससुपूजिते वैदिकमार्गप्रदर्शयति जय जय हि मधुसूदनकामिनि धनलक्ष्मीरूपेण सदा पालय मा इति श्रीअष्टलक्ष्मीस्तोत्रं सम्पूर्णम् श्रीमहालक्ष्माष्टकस्तोत्रं नमस्ते स्तु श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते करुणारूढे सर्वपापहरि देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते दे। सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवि महालक्ष्मी नमोस्तु ते दे। आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगाग्नियोगसम्बोधे लक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारोद्रे महाशक्ति महोदरे महापापहरि देवी महालक्ष्मी नमोस्तु ते दे। पद्मासनास्ति देवि दे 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 परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी नमोस्तु ते श्वेतं वरदरे नानालङ्कारभूषिते जगस्ति दे जगन्माता महालक्ष्मी नमोस्तु ते महालस्मष्टकस्तोत्रम्यं पटे भक्तिमानरः स सर्वसिद्धिमहाप्नोति राजं प्रापोन्मति सर्वदा एककाले पटे नित्यं महापापविनाशनं द्विकालं यं पटे नित्यं धनधान्यसमन्वितं त्रिकालं यं पटनित्यं महाशत्रुविनाशनं महालक्ष्मीपवन्नित्यं प्रसन्नवरदशुभम् इति श्रीमदिन्द्रिकृतमहलस्मष्टकस्तोत्रं सम्पूर्णम् श्रीलक्ष्मीवरलक्ष्मीकल्याणलक्ष्मी श्रीलक्ष्मी ലക്ഷ്മി കല്യാണ ലക്ഷ്മി ശ്രീഹരിഹൃദയാവാസു വിഹാരത്തിയാ ബിളു വിഹാരതി ನಮ್ಮ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟ ಆದರೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಳ್ಳಿ ಫ್ರೆಂಡ್ಸ್ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಕಮೆಂಟ್ ಮಾಡಿ ಥ್ಯಾಂಕ್ ಯು ಫಾರ್ ವಾಚಿಂಗ್